सामने। जल एतानि जल ओम भ्रूणाधचक्षान्ते नमः। जल शुद्धाचमनं समर्पयामि। ओम भ्रूणाधचक्षान्ते नमः। फूल लेकर के कल सुधाय गौरी सुधाय गणनाथाय नमस्तुभ्यं सर्वमंगल मांगले श्रीमदचक्षान्ते कलश गणेशाय नमः। प्रणाम कीजिए। अक्षत इदमायक्षतमृताय नमः। ज्योतिर एते अपरा समर्पयामि। ओम गणपत्याधिपतिदेवताय नमः। ओम गणपत्याधिपतिदेवताय नमः। जलयात्मने पुराणाजनामि। ओम गणपत्याधिपतिदेवताय नमः। ओम भगवान विष्णु यः गच्छातः यः सुप्रातिष्ठिता वरदा भवन्तः अलम् समर्पयामि। ओम भगवते श्री विष्णवे नमः। फूल चंदन ईदं जल एतानि गन्धपुष्पधूपदीपताम्बूल यथा भागिनानाभिविद्यानि समर्पयामि। श्री विष्णवे नमः। थोड़ा फूल लेकर के कर लीजिए। ओम शांताकारं भुजं शयनं पद्मनाभं सुरेशं विश्वाधारं देवं सदृशं समर्पयामि। ओम भगवते श्री विष्णवे नमः। अच्छा विधि रखो, संकल्प के लिए कर सकते, संकल्प के लिए काबल बोलते। मध्यः मासानां मासोत्तरे अखाडे मासे कृष्णपक्षे नमस्यः अपराणां सपरिवारस्य। सब परिवार का नाम। देवनारायण महतो, संतोष भाई, दीपक कुमार, संजीव भाई, राजीव, कृष्णा भाई। सपरिवारस्य सकल मनोरथ सिद्धार्थं भगवान श्री सत्य नारायण पूजन वत्कथा महं करेशे। जल एतानि पार्थाचमण्यानि स्नानानि पूर्णाचमण्यानि समर्पयामि। ओम महालक्ष्मी नमः। फूल समर्पयामि। ओम महालक्ष्मी नमः। जल एतानि गन्धपुष्प इदमायक्षतं समर्पयामि। ओम सरस्वती इहागच्छातः इदं सापुष्पचन्दनं समर्पयामि। ओम मा सरस्वत्यै नमः। जल यः तिष्ठातः जल एतानि पार्थाचमण्यानि स्नानानि पूर्णाचमण्यानि समर्पयामि। ज्योतिर एते अखिला समर्पयामि। ओम नवग्रहै नमः।